नमस्सर्वेभ्यः। गते अध्ययने वयं सिद्धान्तकौमुद्याः मध्ये यत् मङ्गलम् आचरितं भट्टोजीदीक्षितेन तत् ज्ञातवन्तः। सम्प्रति कौमुद्याः दशगणीया प्रक्रिया वर्तते। तस्य आदितः भातिप्रकरणतः पाठः आरप्स्यते। अधुना श्रीवासुदेवमहोदयः प्रस्तौति। महोदय। ओम वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। पूर्वस्मिन् वर्गे वयं मङ्गलाचरणम् अधीतवन्तः। अधुना अस्मिन् वर्गे सिद्धान्तकौमुद्याः पङ्क्तिशः अध्ययनम् अस्माभिः क्रियते। तत्र शेर् न भवति खलु? आम्। दृश्यते खलु एतत्? एवं तर्हि सिद्धान्तकौमुद्याः पङ्क्तिशः अध्ययनं भवति। एवं मङ्गलाचरणादनन्तरं सिद्धान्तकौमुद्यां भादिप्रकरणे तत्र आदौ दशलकाराः प्रदर्श्यन्ते। एवं लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् येषु पञ्चमो लकारश्छन्दो मात्र गोचरः। एवं पंक्तिः उपस्थापिता तत्र द्रष्टुं शक्यते। एवं तत्र आदौ तत्र इत्युक्ते तृतीयाध्यायवर्ति प्रत्ययेषु इत्यर्थः। तत्र इत्यत्र तस्मिन् इत्यर्थे सप्तम्यास् त्रल् इति सूत्रेण त्रल् प्रत्ययः भवति। एवञ्च अस्माभिः ज्ञातं यत् मङ्गलाचरणे अधीतमस्ति यत् अस्मिन् प्रकरणे तृतीयाध्यायवर्ति प्रत्ययाः उपस्थाप्यन्ते। एवञ्च तत्र नाम तृतीयाध्यायवर्तिनः ये प्रत्ययाः तेषु दशलकाराः प्रदर्श्यन्ते। ते च दशलकाराः के इत्युक्ते लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ्। एवं एते दशलकाराः सन्ति। अत्र सर्वत्रैव ल मात्रम् अवशिष्यते, हलन्त्य ल मात्रम् अवशिष्यते। एवञ्च ल इत्यत्र यद्यपि साम्यम् अस्ति तथापि अत्र दशलकाराः इति कुतः उच्यन्ते इति चेत् अत्र अनुबन्धकृतभेदमादाय लकारमात्रेऽपि भेदम् आरोप्य दशलकाराः इति उच्यन्ते। एवञ्च सर्वत्रैव अत्र टकारस्य इत्संज्ञा भवति हलन्त्यमिति सूत्रेण, किञ्च अकारादीनाम् उपदेशे जनुनासिक इति सूत्रेण इत्संज्ञा भवति तयोश्च तस्य लोपः इति सूत्रेण लोपः भवति, ल मात्रम् अवशिष्यते। एवञ्च एते दशलकाराः अस्मिन् प्रकरणे प्रदर्श्यन्ते इति पङ्क्तेः अर्थः। येषु दशलकारेषु पञ्चमः यः लकारः सः छन्दो मात्र गोचरः। अतः उच्यते येषु पञ्चमो लकारश्छन्दो मात्र गोचरः इति। छन्दो मात्र छन्दः नाम वेदः। वेदे एव अस्य लकारस्य प्रयोगः दृश्यते इत्यतः उच्यते येषु पञ्चमो लकारश्छन्दो मात्र गोचरः। पञ्चमः कः लकारः इति चेत् सः लेट् लकारः अस्ति। तत्र लेट् लकार विधायकं सूत्रं भवति लिडर्थे लेट् इति। अत्र सूत्रे छन्दसि लुङ् लङ् लिटः इति सूत्रात् छन्दसि इति अनुवर्तते। एवञ्च तदा लिडर्थे लिङर्थे लेट् इति सूत्रस्य अर्थः कः भवति इति चेत् विध्यादौ हेतुहेतुमद्भावादौ च धातोर्लेट् स्यात् छन्दसि इति। एवञ्च लेट् लकारस्य छन्दसि एव प्रयोगः दृश्यते, लौकिकभाषायाम् अस्य प्रयोगः न दृश्यते। तथापि लौकिकभाषायामपि दशलकाराः सन्ति। कुतः इति चेत्
तत्र लिङ् लकारः अस्ति, सः लिङ् लकारः द्विविधः भवति, आश्रिलिङ् किञ्च विधिलिङ्। एवञ्च आहत्य 10 एव लकाराः भाषायामपि प्रयुज्यन्ते। एतेषां 10 लकाराणाम् अत्र प्रक्रिया प्रदर्श्यते। एवं उपक्रमं प्रदर्श्य प्रथमं सूत्रम् अस्य प्रकरणस्य उपस्थापयति आचार्यः दीक्षितः। वर्तमाने लट् इति। वर्तमाने लट् इति एकं विधिसूत्रमस्ति। एवञ्च अस्माभिः दृश्यते सूत्रे पदद्वयं विद्यते। एकं भवति वर्तमाने इति, अपरं भवति लट् इति। तत्र वर्तमाने इति पदं सप्तम्येकवचनान्तमस्ति, लट् इति पदं च प्रथमान्तमस्ति। अत्र धातोः इत्यस्य अधिकारः आगच्छति, किञ्च विद्यमानात् इति पञ्चम्यन्तं पदम् अत्र अध्याह्रियते। ततश्च आहत्य कः सूत्रार्थः भवति इति चेत् वर्तमाने विद्यमानात् धातोः लट् लकारः भवति। एवं अस्य सूत्रस्य सामान्यः अर्थः आयाति। परन्तु सूत्रार्थे कः किम् उक्तमस्ति? वर्तमाने विद्यमानात् धातोः। परन्तु धातुः वर्तमाने काले न विद्यते, किन्तु धातुवाच्य यः व्यापारः सः एव वर्तमान काले विद्यते। कालस्य धात्वर्थ व्यापारे कालः धात्वर्थ व्यापारे विशेषणमस्ति। अतः सूत्रार्थः परिष्क्रियते। एवञ्च परिष्कृतः सूत्रार्थः भवति वर्तमानकालिक व्यापारवाचकात् धातोः लट् लकारः भवति। एवं अस्य सूत्रस्य परिष्कृतः अर्थः भवति वर्तमानकालिक व्यापारवाचकात् धातोः लट् लकारः भवति। एवं अतएव सिद्धान्तकौमुद्यां किम् उक्तमस्ति? वर्तमान क्रियावृत्तिर्धातुर् लट् स्यात्। वर्तमान क्रियायां वर्तते या क्रिया, तादृश क्रियावृत्तेः धातोः लट् लकारः भवति। अधुना वर्तमानत्वं नाम किम्? वर्तमानकालः कः, तस्य किं लक्षणम् इति चेत् तत्र वर्तमानस्य लक्षणम् उक्तमस्ति। वर्तमानत्वं प्रारब्धा परिसमाप्त क्रियोपलक्षितत्वम्। अस्य लक्षणस्य कः अर्थः? तर्हि या क्रिया प्रारब्धा अस्ति किन्तु असमाप्ता, या क्रिया प्रारब्धा अस्ति किन्तु असमाप्ता, तादृश क्रियोपलक्षितः यः कालः सः वर्तमानः इति उच्यते। यथा माता ओदनं पचति। अत्र पचति इत्यत्र लट् लकारः दृश्यते। स च लट् लकारः वर्तमानकाले विहितः अस्ति। एवञ्च पचति इत्युक्ते पचनक्रिया यावत् प्रभृति आरब्धा अस्ति, चुल्युपरि धारण प्रभृति अधनयनात् प्राक्पर्यन्तं या क्रिया, सा क्रिया प्रारब्धा परिसमाप्त क्रिया। तादृश क्रियया उपलक्षितः यः कालः सः कालः वर्तमानः इत्युच्यते। एवञ्च चुल्युपरि धारण प्रभृति अधनयनात् प्राक्पर्यन्तं पचति इति प्रयोगः भवति। एवञ्च वर्तमाने लट् इति सूत्रस्य अर्थः एवं वर्णितः अस्ति। अतः परम् एते लकाराः धातोः कस्मिन् अर्थे विधीयन्ते, तादृश विधायकं सूत्रम् आगच्छति। वर्त लः कर्मणि च भावे चाकर्मकेभ्यः इति। एतच्च सिद्धान्तकौमुद्याः द्वितीयं सूत्रमस्ति। अत्र अस्य सूत्रस्य व्याख्यानकाले वाक्यद्वयम् आश्रित्य अस्य सूत्रस्य व्याख्यानं क्रियते। एवञ्च लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रं विभज्य द्विधा क्रियते। तत्र प्रथमं वाक्यं भवति लः कर्मणि च इति, द्वितीयं वाक्यं भवति भावे चाकर्मकेभ्यः इति। एवञ्च प्रथमवाक्यस्य कः अर्थः इति वयं पश्यामः। तत्र प्रथमं वाक्यं भवति लः कर्मणि च। एवञ्च अत्र लः इति प्रथमबहुवचनान्तमस्ति, कर्मणि इति सप्तम्यन्तमस्ति, सप्तम्येकवचनान्तमस्ति, च इति अव्ययमस्ति। अत्र
सूत्रे धातोः इति पञ्चम्यन्तम् अधिक्रियते, तस्य च बहुवचनान्ततया विपरिणामः भवति, एवं च धातोः इत्यस्य धातुभ्यः इत्यर्थः आगच्छति। अत्र सूत्रे चकारः पठितः अस्ति, तेन चकारेण कर्तरि कृत् इति सूत्रात् कर्तरि इति अपकृष्यते, सकर्मकेभ्यः इत्यस्य च अध्याहारः भवति। एवं च प्रथमवाक्यार्थः एवं भवति, लकाराः सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च भवन्ति। सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च भवन्ति इति प्रथमवाक्यार्थः सम्पद्यते। द्वितीयवाक्यार्थः कः भवति इति चेत् तत्र द्वितीयं वाक्यमस्ति भावे चाकर्मकेभ्यः। अत्र भावे इति सप्तमी एकवचनान्तमस्ति, च इति अव्ययमस्ति, किञ्च अकर्मकेभ्यः इति पंचमी बहुवचनान्तमस्ति। अत्रापि पूर्ववाक्यात् नाम लह कर्मणि च इति वाक्यात् लह इति प्रथम बहुवचनान्तम् अनुकृष्यते। अत्रापि धातोः इत्यस्य अधिकारः आगच्छति, तस्य च बहुवचनान्ततया विपरिणामः भवति, एवं च धातोः इत्यस्य धातुभ्यः इत्यर्थः भवति। अत्रापि चकारः दृश्यते, तेन च चकारेण कर्तरि कृत् इति सूत्रात् कर्तरि इति सप्तम्यन्तम् अनुकृष्यते। एवं च द्वितीयवाक्यस्य अर्थः भवति अकर्मकेभ्यः धातुभ्यः लकाराः भावे कर्तरि च भवन्ति। एवं द्वितीयवाक्यार्थः समायाति। एवं च प्रथमवाक्यार्थः भवति सकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि कर्तरि भवन्ति, अकर्मकेभ्यः धातुभ्यः लकाराः भावे कर्तरि च भवन्ति। एवं वाक्यद्वयं परिकल्प्य अस्य सूत्रस्य व्याख्यानं क्रियते। एवं आहत्य अस्य सूत्रस्य संग्रहः कथं भवति इति चेत् अत्र संग्रहं दर्शयामि। तत्र प्रथमं वाक्यं लकाराः सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च भवन्ति इति यत् प्रथमवाक्यमस्ति, तत् प्रथमवाक्यं सकर्मक धातुविषयकम् अस्ति। कुतः इति चेत् तत्र कर्मणि लकाराः विधीयन्ते, एवं च कर्म सकर्मक धातूनामेव संभवति, अकर्मकेषु कर्मत्वं न संभवति। अतः कर्मणि इति अंशस्य अकर्मकेषु बाधितत्वात् प्रथमं वाक्यं सकर्मक धातुविषयकम् अस्ति। अतएव सकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि कर्तरि भवन्ति इति प्रथमवाक्यार्थः सम्पद्यते। एवं च सकर्मकेभ्यः भावे लकाराः न भवन्ति। यदि सकर्मक धातुभ्यः अपि भावे लकाराः स्वीक्रियन्ते, तदा देवदत्तेन घटः क्रियते इत्यादौ भावलकारेण कर्मणः अनभिहितत्वात् द्वितीया स्यात्। यदि देवदत्तेन घटः क्रियते इत्यत्र क्रियते इति क्रिधातुः सकर्मकः अस्ति, तत्र यदि भावे लकारः स्वीक्रियते तदा भावः उक्तः भवति, कर्ता कर्म च अनुक्तं भवति, एवं कर्मणः अनुक्तत्वात् तत्र अनुक्ते कर्मणि द्वितीया विभक्तिः प्राप्नोति। ततश्च देवदत्तेन घटं क्रियते इति अनिष्टवाक्यस्य आपत्तिः भवति। तेन घटः क्रियते इत्यत्र दोषः सम्पद्यते। अतः एवं परम्परायां वाक्यद्वयकल्पनं कृत्वा अस्य व्याख्यानं कृतमस्ति। अतः एव मयापि वाक्यद्वय परिकल्प्य एव अत्र व्याख्यानं क्रियते। एवं अत्र देवदत्तेन घटः क्रियते इत्यादौ भावलकारेण कर्मणः अनभिहितत्वात् द्वितीया प्राप्नोति। अतः प्रथमवाक्यं सकर्मक धातु विषयकमस्ति, किंच सकर्मक धातुभ्यः भावे लकाराः न भवन्ति इति प्रथमः संग्रहः अस्ति। द्वितीय संग्रहः, द्वितीयं वाक्यं यदस्ति भावे चाकर्मकेभ्यः, तत्र अकर्मकेभ्यः इति साक्षात् उक्तमस्ति, ततश्च तद्वाक्यम् अकर्मक धातु विषयकमस्ति इति ज्ञायते। एवं च अकर्मक धातुभ्यः लकाराः कर्तरि भावे च भवन्ति।
अत्र प्रश्नः अस्ति यत् अकर्मकपदेन केषां ग्रहणं, तदा उच्यते यत् अकर्मकपदेन अत्र अविवक्षितकर्मकाः अपि गृह्यन्ते, एवञ्च अविवक्षितकर्मकाः अपि अकर्मकत्वेन गृह्यन्ते, ततश्च अविवक्षितकर्मकधातुभ्यः अपि भावे लकाराः भवन्ति। एवञ्च देवदत्तेन भुज्यते इत्यादौ यद्यपि अत्र ओदनरूपं कर्म अस्ति, तथापि वाक्ये तस्य प्रयोगः नास्ति इति भुज् धातुः अविवक्षितकर्मकः अस्ति। एवञ्च तस्यापि अकर्मकपदेन अत्र ग्रहणं भवति, ततश्च भुज् धातोः अपि भावे लकारः संभवति। तेन देवदत्तेन भुज्यते इत्यादौ अतएव उच्यते देवदत्तेन भुज्यते इत्यादौ सतः अपि ओदनरूपकर्मणः अविवक्षायां भावे लकारः अस्ति एव। अत्र भुज्यते भावे एव लकारः अस्ति, तेन देवदत्तेन भुज्यते इति भाववाक्यमस्ति। एवं अत्र वाक्यद्वयम् आश्रित्य लह कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रं विचार्यते। तत्र च वाक्यद्वयं भवति, तेन वाक्यार्थद्वयम् आगच्छति, एवञ्च तस्य संग्रहः अत्र उक्तः अस्ति। अत्र सूत्रे इतोपि नैके विचाराः सन्ति, ते विचाराः अग्रिमकक्षायाम् आलोच्यन्ते। अधुना अत्रैव समापयामः। धन्यवादः सर्वेभ्यः। अतः महोदय एक निमिषम्।